प्रधानमंत्री नरेंद्र मोदी दृश्यश्रव्य माध्यमेन विधिमन्त्रिणां विधिसचिवानाम् अखिल भारतीय सम्मेलनस्य उद्घाटनसत्रं सम्बोधयिष्यति। केन्द्रीय विधि न्याय मन्त्री किरेन रिजिजू सम्मेलने मुख्य वक्ता अस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्यां वैज्ञानिकौद्योगिक अनुसंधान परिषदः सभायाः उपवेशने आध्यक्ष्यं निर्वक्ष्यति, यस्मिन् संघटनस्य कार्याणां समीक्षा, आगामी कार्याणां परिकल्पना च चर्चिष्येते। केन्द्रीय वित्तमन्त्रिणा निर्मला सीतारमणेन प्रमुखासु अर्थव्यवस्थासु अपचितिस्थितौ चिन्ता प्रकटिता। वैश्विक प्रातिकूल्येऽपि भारतीय अर्थव्यवस्था अग्रे वर्धते। अस्मिन् वित्तवर्षे 7% वृद्धिर्सम्भाव्यते। विदेश मंत्री डॉक्टर एस जयशंकरः मिस्रदेशस्य द्विदिवसीयायां यात्रायां स्वीयेन समकक्षेण समेह शौकी इत्यमुना सह मिथः प्रगतये द्विपक्षीय क्षेत्रीय अन्ताराष्ट्रिय प्रकरणेषु चर्चिष्यति। मिस्रदेशे भारतीय समुदायस्य जनैः सह संवदिष्यति च। तुर्की देशे अंगार आकरे विस्फोटकारणेन 25 श्रमिकाः मृत्युमुपगताः। 11 श्रमिकाः आकरात् सकुशलं बहिरागतवन्तः। उद्धारकार्याणि सत्वरं प्रवर्तितानि। महिला एशिया क्रिकेट चषक स्पर्धायाः अन्तिमे चक्रे भारत श्रीलङ्कयोर्मध्ये अद्य द्वन्द्वः क्रीडिष्यते। अधुना यावत् स्पर्धासु 8 वारं भारतीयं दलम् अन्तिमं चक्रं प्राप्तवत्। अद्य स्पर्धां विजेतुं प्रयतिष्यते। अभिवादये, अहमस्मि प्रज्ञा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विशदीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी श्वः विधिमन्त्रिणां विधिसचिवानां च अखिल भारतीय सम्मेलनस्य उद्घाटनसत्रं दृश्यश्रव्यमाध्यमेन सम्बोधयिष्यति। गुजरातप्रदेशस्य एकतानगरे द्विदिवसीयं सम्मेलनं विधिन्यायमन्त्रालयेन आयोज्यते। सम्मेलनस्य उद्देश्यः नीतिनिर्मातृभ्यः भारतीय विधि न्यायिक प्रणाल्या सम्बद्धेषु प्रकरणेषु चर्चायै मञ्चप्रदानमस्ति। अनेन सम्मेलनमाध्यमेन प्रदेशाः, केन्द्रशासितप्रदेशाश्च स्वीयाः सर्वोत्तमप्रथाः उपस्थापयितुं, नूतनविचारान् प्रकाशयितुं, मिथः सहयोगे प्रवृद्धये च सक्षमाः भविष्यन्ति। सम्मेलने वैकल्पिक विवाद समाधान तन्त्रेण समं त्वरित न्यायस्य कृते मध्यस्थता, विधि संरचनायाः समग्रमुन्नयनम्, अप्रचलित विधीनां निष्कासनं, न्यायप्राप्तौ परिष्कारः, विलम्बित प्रकरणेषु नैयून्यं, सत्वरस्य समाधानस्य सुनिश्चयं, केन्द्रप्रदेशानाम् उत्कृष्ट समन्वयार्थं प्रदेशानां विधेयकैः सम्बद्धेषु प्रस्तावेषु ऐकरूप्यं, प्रदेश विधिप्रणाल्याः दृढीकरणम् इत्यादयः विषयाः चर्चिष्यन्ते। केन्द्रीय विधि न्याय मन्त्री किरेन रिजिजू सम्मेलने मुख्यवक्ता अस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्यां वैज्ञानिकौद्योगिकानुसन्धान परिषदः सभायाः उपवेशने आध्यक्ष्यं निर्वक्ष्यति, यस्मिन् संघटनस्य कार्याणां समीक्षा, आगामी कार्याणां परिकल्पना च चर्चिष्येते। वैज्ञानिकौद्योगिकानुसन्धान परिषदः सभा ऊनविंशत्युत्तर-2000 वर्षे विरचिता। सभायाः कार्यकालं 3 वर्षात्मकं भवति। वैज्ञानिकौद्योगिकानुसन्धान परिषदः सभायाः अध्यक्षः प्रधानमन्त्री भवति। सभेयं परिषदः सर्वोच्चनिकायमस्ति, यस्योपवेशनं प्रतिवर्षमेकवारं भवति।
अस्मिन् उपवेशने विज्ञान प्रौद्योगिकी मंत्री डॉक्टर जितेन्द्र सिंहः, वित्तमन्त्री निर्मला सीतारमणः, वाणिज्य मंत्री पीयूष गोयलोपि सम्मिलिताः भविष्यन्ति। उपवेशने प्रशासनस्य प्रधान वैज्ञानिकम् अजय सूदमतिरिच्य राष्ट्रिय ताप विद्युत निगमः, भारत हैकोश घटकाः देशस्य प्रत्येकस्मिन् भागे अंकीय अधिकोष व्यापारस्य लाभान् सुनिश्चेतुं स्थापयिष्यन्ते। सार्वजनिक क्षेत्रस्य 11, स्वायत्त क्षेत्रस्य 12 अधिकोषाः अपि च एकः लघु वित्ताधिकोषः अस्मिन् कार्ये सहभागित्वं कुर्वन्तः सन्ति। वास्तविक केन्द्ररूपेण एतानि केन्द्राणि स्थापयिष्यन्ते, येषु नैकाः सुविधाः प्राप्स्यन्ते, यथा अधिकोष विवरणं, धनस्य स्थानान्तरणं, ऋणावेदनं, नामाङ्कनादयः। उपभोक्तृभ्यः एषः अनुभवः लाभप्रदः भविष्यति, अपि च ते वित्तीय साक्षरतां प्रसारयिष्यन्ति। वित्तमन्त्री निर्मला सीतारमणः अर्थव्यवस्थासु प्रचाल्यमानां न्यूनतामालक्ष्य चिन्तां प्रकटितवती। अन्ताराष्ट्रिय मौद्रिक कोषस्य मुख्यालये अन्ताराष्ट्रिय मुद्रा वित्तीय समितेः सभां सम्बोधयन्ती निर्मला सीतारमणः प्रावोचत् यद् वैश्विक बाधारता भारतीय अर्थव्यवस्था समुचित दिशि एव भविष्यति, अपि च तया भारतीय अर्थव्यवस्थायां 7% मितात्मिक वृद्धेः अनुमानमपि प्रकटितम्। वित्तमन्त्रिणा 80 कोटितोपि अधिक निर्धनेभ्यः निःशुल्क खाद्यान्न उपलब्धतायाः स्थितिविषये अपि वर्णितम्। विदेश मन्त्री डॉक्टर एस जयशंकरः अद्य इजिप्ट देशस्य द्विदिवसीय यात्रायै गमिष्यति। यात्रारतः जयशंकरः मिस्रदेशस्य विदेश मन्त्री सामेह शोकरी इत्यनेन सह द्विपक्षीय क्षेत्रीयान्ताराष्ट्रिय विषयेषु च विमृश्यति। सः मिस्रदेशे भारतीय समुदायेन सह संवदिष्यति च। भारत मिस्र देशयोः सुदृढः मैत्री सम्बन्धः अस्ति। अस्मिन् वर्षे द्वयोः देशयोः कूटनीतिक सम्बन्धस्य 75 वर्षाणि पूर्णं गतानि। भारतेन G20 समूहस्य अध्यक्षत्वेन मिस्रदेशम् अतिथिदेशरूपेण आमन्त्रितम्। इजिप्ट भारतस्य बृहत्तमेषु व्यापारिक सहभागिषु अन्यतमः अस्ति। 21-22 वर्षे भारत मिस्रदेशयोः मिथः व्यापारः $7.26 कोटि रूप्यकाणां नूतनानि ऊर्ध्वतानि स्पृष्टवान्। भारतेन मिस्रदेशे $3.15 कोटि अधिक राशेः निवेशः विहितः। इजिप्ट देशे सम्प्रति 50तोप्यधिकाः भारतीय साहचर्याः विनिर्माणक्षेत्रे, रसायनेषु, ऊर्जायाम्, आधारभूत संरचनेषु च कार्यं कुर्वन्ति। तुर्की देशस्य उत्तरी बाटिन प्रान्ते ट्रांसफॉर्मर इति विद्युद् उपकरणकारणात् अंगार आकरे जातायां विस्फोटघटनायां 49 श्रमिकाः बद्धाः जाताः। 11 श्रमिकाः यथा कथञ्चित् प्रयासैः आकरात् बहिरागमने सफलीभूताः, परं 25 श्रमिकाः मृत्युम् उपगताः सन्ति। तुर्की देशस्य आपदा प्रबन्धन प्राधिकरणेन कथितं यत् विस्फोटः अंगाराकरे ट्रांसफॉर्मर इत्यस्य कारणेन अभवत्। अस्य स्वामित्वं प्रदेशस्य तुर्की हाज कोल एंटरप्राइजेस इत्यधिकृतमस्ति। विस्फोटः अंगाराकरस्य प्रवेशद्वारात् 300 मीटर् मितं निम्नस्थाने जातः। आकरे व्रणिताः जनाः चिकित्सालये उपचर्यन्ते। ये शिक्षकाः उच्चवेतनकारणेन अभ्याहत कार्यक्रमे भागं गृहीतवन्तः तेषां निष्कासनस्य वार्तां श्रुत्वा हंगरीदेशे छात्राः, अभिभावकाश्च शिक्षकाणां समर्थने सप्ताहद्वये द्वितीयस्य प्रमुखसभायाः विरोधं कृतवन्तः। अस्य सप्ताहस्य आरम्भे प्रधानमन्त्री विक्टर ओर्बनस्य प्रशासनद्वारा 25 वर्षपर्यन्तं शिक्षकाणां वेतनमाने वृद्धेः कृता प्रतिज्ञा अस्मिन् आन्दोलने बहुकार्यं कृतवती। प्रशासनेन कथितं यत् शिक्षकाणां वेतनमाने वृद्धिः भविष्यति। ब्रिटेनस्य प्रधानमन्त्री लिज ट्रसः वित्तमन्त्रीं क्वासी क्वातेगम् इत्यमुं पदात् निष्कासितवान्। भारत ब्रिटेन देशयोः मध्ये मुक्तव्यापारसन्धिविषये गतिरोधः निरन्तरं वर्धमानोऽस्ति। इदमालक्ष्य एव प्रधानमन्त्री लिज ट्रस इत्यनेन एतत् पदं स्वीकृतम्।
एतेन निर्णयेन वर्तमान वित्तीय स्थिति विषये सर्वकारस्य संकटः अधिकं वर्धयितुं शक्नोति। ब्रिटिश प्रधानमन्त्री लिज ट्रस इत्यनेन पूर्व कंजर्वेटिव इति संरक्षी नेतृत्वस्य पूर्व प्रत्याशी जेरेमी हंट इत्येषः नूतन वित्तमन्त्रीरूपेण नियुक्तः। सममेव तेन समवायकरे न्यूनीकरणस्य प्रस्तावोऽपि निरस्तीकृतः। ट्रस इत्यनेन एतदपि उद्घुष्टं यत् 2023 वर्षस्य अप्रैल मासादारभ्य समवायकरं 25% यावत् वर्धयिष्यति। अर्थव्यवस्थायै मोदावहा वार्ता। देशस्य निर्यातः सितंबर मासे प्रायः 4% वृद्ध्या सह प्रायः 35 अरब डॉलर मितात्मकः अभवत्। यद्यपि अस्मिन् काले व्यापारहानौ प्रायः 25 अरब डॉलर मितात्मिका वृद्धिर्जाता। वाणिज्य मन्त्रालयेन प्रख्यापित तथ्यानुसारं सितंबर मासे देशस्य आयात राशिः वार्षिकम् 8% 61 अरब डॉलर मितमभवत्। अनेन कारणेन व्यापारे हानिर्प्रचलति। ध्यातव्यं यत् गतवर्षस्य सितंबर मासे व्यापारहानिः 22 अरब डॉलर मितमासीत्। मन्त्रालयानुसारम् अस्य वित्तवर्षस्य प्रथमे षाण्मासिके काले देशस्य निर्यातराशौ प्रायः 17% वृद्धिर्जाता। अनेन निर्यातराशिः 31 अरब डॉलर मितात्मिका अस्ति। आयातराशिः 38% वृद्ध्या सह 80 अरब डॉलर मितात्मिका अस्ति। तत्रैव अस्मिन् काले व्यापारहानिः 48 अरब डॉलर मितात्मिका वर्तते। क्रीडा वार्तायां भारत श्रीलंका देशयोर्मध्ये महिला क्रिकेट एशिया चषक क्रीडा अद्य भविष्यति। एषा स्पर्धा बांग्लादेशस्य सिलहट इति स्थाने क्रीडिष्यते। महिला एशिया चषकस्य अन्तिमद्वन्द्वे पञ्चमवारं भारतं श्रीलंका च परस्परं क्रीडिष्येते। भारतीय दलम् अधुना यावत् क्रीडितानां सर्वेषाम् 8 संस्करणानाम् अन्तिमद्वन्द्वे प्रविष्टवदस्ति, यस्मिन् भारतं 6 वारं एशिया विजेता अभवत्। तत्रैव श्रीलंका प्रथमाम् उपाधिं प्रतीक्षते। प्रियाः दर्शकाः, अस्माकं साप्ताहिक संस्कृत कार्यक्रमस्य वार्तावल्याः नूतनाङ्कस्य प्रसारणम् अद्य सायं 6:30 भविष्यति। पुनः प्रसारणं च श्वः रविवासरे प्रातःकाले 7 भविष्यति। एतत् वार्ता संस्करणं धर्म संग्रहः। सद्य एव प्रधानमन्त्री नरेन्द्र मोदी उज्जैनस्य दक्षिणमुख ज्योतिर्लिङ्गस्य राजाधिराजस्य कालाधिराजस्य श्रीमहाकाललोकस्य तीर्थ संस्कृति चेतनां संवर्धयितुं कृतवान् भव्यं लोकार्पणम्। जो संस्कृत है उसका निचोड़ हर हिंदुस्तानी भाषा में है। ऐसी कोई भाषा ही नहीं है जिसमें संस्कृत का प्रभाव न हो, उसके शब्द न हो या उसके विचार न हो। जादूगर सैया छोड़ो मोरी बैया, हो गया रात अब घर जाने दो। प्रिय दर्शकाः, वार्तावल्याः प्रसारणं शनिवासरे सायं 6:00 भविष्यति। पुनः प्रसारणं च रविवासरे प्रातः 7:30 भविष्यति। एतत् वार्ता संस्करणम् अधुना